अजामिलो नाम महेश्वरपुरान् चरन् विभो धर्मप्रधान गोश्रमी गुरोर्गिरा कारणमेत्य दुष्टवान् सुदुष्टशीरां कुरटां मदाकुलाम् स्वतः प्रशान्तोऽपि तदा हृताशयः स्वधर्ममुत्सृज्यतया समारमन् अधर्मकारी दशमे भवन् पुनः ददौ भवन्नामयुते सुतेरतिम् समृत्युकाले यमराजकिङ्करान् भयङ्करान् स्त्रीन् अभिलक्षयन् धिया पुरा मनाक्त्वत्प्रतिश्वासनाबलात् जवावनारायणनामकं सुतम् दुराशयस्यापि तदात्मनिर्गतत्वदीयनामाक्षरमत्र वैभवात् पुरोऽभिपेतुर्भवदीयपार्षदाः चतुर्भुजात्पीतपटा मनोहराः अमुं च सम्पाश्य विकर्षतो भटान् विमुञ्चतेत्यारुधुर्बलादमे निवारितास्ते च भवज्जनैस्तदा तदीयपापं निखिलं न वेदयन् भवन्तु पापानि कथं तु निष्कृते कृते विभो दण्डनमस्ति पंडिताः न निष्कृति किं विदिता भवादुषाम् इति प्रभो त्वत्पुरुषाववाशिरे श्रुतिस्मृतिभ्यां विहिता व्रतादयः पुनन्ति पापं न लुनन्ति वासनाम् अनन्ति सेवाति निकुन्तचिद्वयीम् इति प्रभो त्वत्पुरुषाववाशिरे अनेन भोजन्म सहस्रकोटिभिः कृतेषु पापेष्वपि निष्कृतिकृता यदग्रहीन्नाम भयाकुलो हरेः इति प्रभो त्वत्पुरुषाववाशिरे नृणामबुद्ध्यापि मुकुन्दकीर्तनं दहत्यघौघान् महिमाश्च तादृशः यथाग्निरेधांसि यथौषधं गदान् इति प्रभो त्वत्पुरुषाववाशिरे इति रीत्यैर्याम्य भटैरपासुते भवद्भटानां च गणे तिरोहिते भवत्स्मृतिं कञ्चन कालमाचरन् भवत्पदं प्रापि भवद्भटैरसौ स्वकिङ्करावेदनशङ्कितो यमः त्वदङ्घ्रिभक्तेषु न गम्यतामिति स्वकीयवृत्त्या न हि शिक्षदुच्चकैः सदेव वातारयनाथ पाहि माम्।